ശുഭം കോതി മൈത്രേ ഗുരുക്കുലാ അത്ര ഗുരു മഹത് വർണിത്തും സമാഗത ഗുരോ മഹിമാ വർണിത് സംസ്കൃത ഭാഷാ ഏക ശ്ലോക ഉദ്ധരതിരണാരേ സന്ദർശാവ वयं सर्वे जानीमः यत् भारतीयपरम्परायां गरीयान् भवति गुरोः स्थानं गुरुः ब्रह्म गुरुः विष्णुः गुरुरे वा महेश्वरः साक्षादि वा अक्षिपचगामी परब्रह्म एव गुरुः इति गुरोः महत्त्वम् वर्णयति अस्मदीया संस्कृतिः परम्परायाम् अस्यां परमगुरुत्वेन व्यासमहर्षिणं मन्यामहे तदर्थमेव व्यासपूर्णिमा गुरुपूर्णिमा इति समाचरामः व्यासश्च पराशरस्य पुत्रः कृष्णद्वैपायनः वेदव्यासः नाम्ना प्रसिद्धः एषः मुख्यरूपेण

तथैव गुरुरपि शिष्यजीवने सर्वदा शान्तिम् आनन्दम् उत्साहं च वर्धयति एवमेव श्रीकृष्णस्य एका कथा अस्ति एकदा वसुदेवः देवकी च सान्दीपनीनामा आचार्यं स्मृत्वा तं समीपं जगमतुः ते ऊचुः भगवन् अस्माकं पुत्रः कृष्णः भ्राता च बलरामः ವಿದ್ಯಾಂ ಶಿಕ್ಷೇತಾಂ ಇತಿ ಇಂದೀಪ ತಿಷ್ಯ ಕಾಳಿನ ಗುರುದಕ್ಷಿಣಾ ಆಗುತ್ತೀಪುತ್ರದ್ರೆ ಮರಣಂ ಗೊತ್ತ ಶಕ್ಯ ತುರ್ಜೀವ तदेव मम गुरुदक्षिणा इति कृष्णः बलरामश्च समुद्रं गत्वा असुरं पञ्चजनं जघ्नतुः कृष्ण ततः यमलोकं गतौ कृष्णः यमराजं नमस्कृत्य सान्दीपनिपुत्रम् पुनरानाय अयच्छत् सान्दीपनिः तं पुत्रं दृष्ट्वा हर्षपूर्णः अभवत् सः उवाच हे कृष्ण ಭಗವಾ ಗುರೋ ಮಹತ್ವ ತ್ರ್ಶಿತ ಶಿಷ್ಯವಸಿ ಗುರೋರನುಗ್ರಹೇ ಸಹ ಅಪೂರ್ಣ ಸ್ವಯಮೇ ಜಗತಿ ಗುರು ಮಹತ್ವ ಪ್ರಕಟಿತ ಸಾರ್ಥಕಿ ವಾಕ್ಯ ಕೃಷ್ಣ ವಂದೇ ಜಗದ್ಗುರು ಅಥವಾ एव अयम् सन्देशः गुरुशब्दस्य महत्वं वा वर्णयति भवतां समेषामपि मध्ये स्थिताय तं परमगुरुं भगवन्तं प्रणम्य गुरुः इति पदस्यार्थो स्पष्टीक्रियते मया गु इति पदस्यार्थो भवति अन्धकारः रु इति पदस्यार्थो भवति निवारकश्च अधुना गुरुः इति पदस्यार्थो पर्यवस्यति प्रकाशार्थे प्रकाशस्वरूपः गुरुः ज्ञानस्वरूपः गुरुः साक्षात् व्यासस्वरूपश्च गुरुः यदि मिलन्ति भवन्तः व्यासेन सह यदि मिलन्ति भवन्तः ज्ञानेन सह

कञ्चन श्लोकम् उद्धरति समञ्चितमव्ययम् परमप्रकाशमगोचरम् भेदमर्जितमप्रमेयमनन्तमाध्यमकल्मषम् प्रकाशस्वरूपम् इन्द्रियातीतं भेदरहितम् अप्रमेयम् अनन्तम् अध्यात्मकल्मषरहितं निर्मलं वेदान्तसारस्वरूपम् अद्वयं परमोत्तमम् अज्ञानशून्यं तादृशीं पवित्रस्वरूपां गुरुपादुकां मम हृदयान्तः अहं चिन्तयामि इति भारतीयपरम्परायाम् मातृदेवो भव पितृदेवो भव आचार्यदेवो भव इति उपनिषदि प्रसिद्धानि वाक्यानि दृश्यन्ते आचार्यः नाम गुरुः हिन्दीभाषायाम् एवं कथ्यते करता करे वर्णितम् अस्माकं परम्परायां देवेषु अपि गुरुं पश्यामः श्रेष्ठसंस्कृतिः न संस्कृतिः इति वक्तुं प्रौढाः एवं वसुदेवसुतं देवं कं स देवकी परमानन्दं कृष्णं वन्दे भगवान् कृष्णः अस्य जगतः गुरुत्वेन स्तुतः अस्ति सः कस्यापि व्यक्तिविशेषस्य एव गुरुः न अपि तु अस्य सम्पूर्णस्य चराचरजगतः गुरुः इति अस्माभिः स्तूयते एवमेव शिवोऽपि परमगुरुत्वेन स्तुवन्ति जनाः एवं च श्लोकमेकम् विद्यते शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्ता वन्दे गुरुपरम्परा चाणक्यः अपि गुरोहो विषये भणति यत। गुरुहीनं प्रचक्षेत शास्त्रं गुरोः वाक्यं न लङ्घयेत् इति अस्य चाणक्यस्य एव

एका गीति ही प्रसिद्धा गुरु महिमे गरी में।

इत्यनेनैव श्लोकेन ज्ञायते गुरोराशीर्वादेन सर्वमपि साधयितुं शक्यम् इति तेन विना केऽपि किमपि साधयितुं न शक्नुवन्ति एवमेव संस्कृतभाषायां गुरोः महत्त्वम् एवं वर्णयति पद्यमिदं अपरः अयं श्लोकः विश्वामित्रशतानन्दो दादलिस्तैतिलिस्तथा सा ब्रह्मांशो योगिनां ज्ञानिनां गुरुः भारतीयपरम्परायाम् प्रसिद्धाः केचन श्रेष्ठाः गुरवः सन्ति यथा श्रीरामस्य विश्वामित्रो श्रीकृष्णस्य सान्दीपनिः पाण्डवकौरवानां गुरुद्रोणाचार्यः भगवतः हनुमतः सूर्यः देवगुरुः बृहस्पतिः दैत्यगुरुः शुक्राचार्यः एते प्रसिद्धाः अनेके गुरवः अस्माकं परम्परायां मूर्धन्यमानाः विराजन्ते दौम्यः इति ಕಷ್ಟಿತ್ ಗುರು ಆರುಣಿ ಉಪಮನ್ಯು ಭೈದಶ್ಚೈತಿ ತ್ರಯ ಶಿಷ್ಯಾ ಆರುಣಿಮ್ ಆಹೂಯ ಗಚ ಕೇದಾರಕಂ ಬಧಾನ ಆದಿಶತಿ ಗುರೋ ವಚನ ಅನುಸೃತ್ಯ ಆರುಣಿ ಕೇದಾರಕಂ ಭಿಂ ಪ್ರಯತೆ ಅಶಕ್ತ ಆರುಣಿ ಉಪಾಯ ಅಪಶ್ಯನ್ ಕೇದಾರಕಂಡೇತೆ ಕಾಳಾಂತರೆ ದೌಮ್ಯ ಭೋ ಅರುಣೆ ಕ್ವೀ ಆಹ್ವತಿ ಝಟಿತಿ ಆರುಣಿ ಗುರೋ ಅಗ್ರೆ ಉಪಸ್ಥಿತೆ ವೃತ್ತ ದೌಮ್ಯ ಆನಂದಿನ ಆಶೀರ್ವಾಂ ಪ್ರಾದ ಅಸ್ಮು ಗುರುಭಕ್ತಿ ಭಜ್ಞಾ ದಾರ್ಯ

ಇತ್ತಂ ಇಂ ಭರ್ಣಿತ ಅಸ್ರು ಪ್ರಾರ್ಥನೀಯ ಗುರುವೆ ಕಲಿಷು ಕಲಿಷು ಸದ್ಗುರು ಸುಳ್ಳಿ ನಡುವೇ ಸತ್ಯವನಾಡಲುಕಲಿಷು ಸತ್ಯವನಾಡಲು ಸತ್ಯವನಾಡಲುಕಲಿಷು నడవే నగూ కలిసూ స్వాస నడ నిస్వాతయూ కలిసూ అందివర నడవే ధీరన కలసినడవర నడే ధీరనగలు కలసూ ధర యాష్టర నడవే జనూ కలసూ కలిసూ గు सद्गुरुवे नी कलिषु एवं प्रार्थयेत् तथा श्रीगुरुवे अरुवे शरण एवमेव इतोपि एकः श्लोकः विद्यते एकमप्यक्षरं यस्तु गुरुशिष्यं शिष्यं प्रबोधयेत् पृथिव्यां नास्ति तद्द्रव्यं यद्दत्त्वा चान्द्रिणी भवेत् अस्य श्लोकस्य तात्पर्यं यदि गुरुः शिष्याय केवलम् एकमपि अक्षरं बोधयति तर्हि तस्य उपकारस्य प्रतिदानाय पृथिव्यां किमपि द्रव्यं न विद्यते यत्किञ्चित् दत्वा शिष्यः गुरोः ऋणात् मुक्तः कदापि न भवति इति एवं सर्वेषु जीविषु भूतं गुरुं कायेन वाचा मनसा वन्दामहे इत्युक्त्वा मद्वचनात् विरमामि त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या द्रविणम् त्वमेव त्वमेव सर्वम् मम देव देव एता पर्यन्तं सर्वे अपि गुरोः महत्वस्य विषयं श्रुतवन्तः अत्र भागग्रहणं कृतवत्यः छात्राः शुभं करोति मैत्री गुरुकुलस्य प्रज्ञा महापद्मा मानसा अरुंधति साक्षी प्रियांका खुशी तथा सुमेधा धन्यवाद